श्रीदीपलक्ष्मीस्तोत्रम्। दीपस्त्वमेव जगतां दयिता रुचिस्ते, दीर्घं तमः प्रतिनिवृत्यमितं युवाभ्यां, स्तव्यं स्तव प्रियमतः शरणोक्तिवश्यं, स्तोतुं भवन्तमभिलष्यति जन्तुरेषः। दीपः पापहरो नॄणां दीप आपन्निवारकः, दीपो विधत्ते सुकृतिं दीपः सम्पत्प्रदायकः, देवानां तुष्टिदो दीपः पितॄणां प्रीतिदायकः, दीपज्योतिः परं ब्रह्म दीपज्योतिजनार्दनः, दीपो हरतु मे पापं सन्ध्यादीप नमोऽस्तु ते। फलश्रुति। या स्त्री पतिव्रता लोके गृहे दीपं तु पूरयेत्, दीपप्रदक्षिणं कुर्यात् सा भवेद्वै सुमङ्गला। इति श्रीदीपलक्ष्मीस्तोत्रम्।